தசகம் 35 ஸ்ரீராமச்சரிதம் தொடர்ச்சி சாந்திரானந்த ராகம். நீத சுக்ரீவ மைத்ரீம் ததனு ஹனுமத துந்துபேகாயமுச்சைः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुभितयुगवत् बद्रिणः सप्तसालान् हत्वा सुग्रीवकाधोत्यदमधुलबलं वालिनं व्याजवृत्त्या वर्षावेलामनैषीर्विरगतरलितस्त्वन्मदङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहितां याहिनीं तां रुच्छानावीच्छदिच्छो धृतमददहिता मार्गणायाहनं रां सन्धे सञ्जाङ्गुलीयं भवनसुदघरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कविभिरविदधा त्वत्प्रिया सप्रयासैः तत्त्वार्थकर्णनोद्यद्गरुधुरजवसम्पादि सम्पादि वाक्य प्रोत्तीर्णानोदिरन्तर्नगरि जनकजां वीक्ष्य तत्त्वाङ्गुलीयं प्रत्युद्योद्यानमक्षच्छवनचनरणः सोढबन्धो दशास्यं दृष्ट्वा पृष्ट्वा चलङ्गां जडिति स हनुमान् मौलिरत्नं तदौते। श्री आञ्जनेयमूर्तिके जय। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द। त्वं सुग्रीवाङ्गदादि प्रबलकपिचमू चक्रविक्रान्तभूमि सक्रोऽभिक्रम्य भारे जनति निशिचरेन्द्रानुजा श्रीयमानः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना प्रात्यरोष प्रास्ताग्नेयास्त्रतेजो त्रिशतुदति गिरा लप्तवान् मध्यमार्गम् गीसैरासान्तरो बाहृदगिरिनिकरैः सेतुमादाप्ययातो यादून्यामत्यदंशा नगसिकरिशिला सालसस्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्रवत्तः पदकपदिकरुन् मारुदैर्मोचितो भूः। सौमित्रिस्त्वत्र शक्तिप्रकृतिकलदसुर्वादजानीतशैल घ्राणात् प्राणानुपेदो व्यकृणुतकुसृति श्लाघिनं मेघनाथं माया चोभेषु वै भीषण वचनकृतस्तम्भनकुम्भकर्णं सम्प्राप्तं कम्पितोर्वीतलमखिलचमु पक्षिणं यच्छिनोस्त्वं गृह्णन् जम्बारि संप्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य विन्दन् कलततिमबला मग्निशुद्धां प्रगृह्णन् देवश्रेणीवरो जीवितसमरमृतैः रक्षदैरुच्चसङ्घैः लङ्घाभद्राच्च सागं निजनकरमघास् सप्रियः पुष्पकेन प्रीतो दिव्याभिषेकैः प्रयुतसमधिकान् वत्सरान् पर्यरंसि मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमप्यहासी सदृग्नेनार्दयित्वा लवणनिशिचरं प्रार्थय शूद्रवासं तावत् वाल्मीकिगेहे कृतवसतिरूपा सुदसीता सुदौते। वाल्मीके त्वत्तु सोत्काभितमधुरकृते राज्यया यज्ञवाडे सीतां त्वय्याप्तुकामे चिदिमविशदसौ त्वञ्च कालार्थितो भूः। हेतो सौमित्रिकाधि स्वयमदसरयो मग्ननिःशेषवृत्त्यैः सागं नागं प्रयादो निजपदमगमो देववैकुण्ठमाद्यं सोऽयम् अत्यावतारकस्तव खलु नियतं पथ्यशिक्षार्थमेवं विश्लेषार्थिर्निराकहद्यजनमपि भवेत् कामधर्मादिशक्त्या नो चेत् स्वात्मानुभूते क्वनु तव मनसो विक्रिया चक्रवाणी सत्वं सत्त्वैकमूर्ते पवनपुरपते व्यातुनो व्याथितापान् सत्वं सत्त्वैकमूर्ते पवनपुरपते व्यातुनो व्याथितापान् सत्वं सत्त्वैकमूर्ते पवनपुरपते व्यातुनो व्याधितापान्। जानकीकान्तस्मरणं जय जय राम राम। श्री हरये नमः।